अस्तु, प्रार्थनाश्लोकैः आरभामहे। ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुर्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। अस्तु, सर्वेभ्यो अस्मिन् वर्गे स्वागतम्। अद्य वयम् इतोपि किञ्चित् शानज् प्रत्ययस्य अभ्यासान् कृत्वा अग्रे सरामः। किञ्चित् नूतनान् अपि पाठान् पश्यामः। अस्तु, प्रथमं वयं शानच् अभ्यासं किञ्चित् कुर्मः। अहम् एकं दर्शयामि। अस्तु, एतद् वयं कुर्मः अद्य। अस्तु, यथा भवन्तः द्रष्टुं शक्नुवन्ति, एषः अभ्यासः अस्माकम् अष्टमे पाठे अस्ति। शिक्षा इति पुस्तके प्रत्येकं पाठे शत्र अथवा शानच् प्रत्ययानां विषये एकः भागः अस्ति। सप्तसु विभक्तिषु अपि च त्रिषु लिङ्गेषु एवं अभ्यासाः सन्ति। भवन्तः वयं कांश्चन अभ्यासान् पूर्वं कृतवन्तः, परन्तु भवन्तः कृपया पुस्तकं पश्यन्तु। इतोपि अभ्यासाः सन्ति, अग्रे अपि वयं तान् कुर्मः। इदानीम् एतम् अभ्यासं कुर्मः। अस्तु, अत्र अहम् अत्र व्यापितवान्। अत्र शब्दाः सन्ति, अत्र अहं तान् व्यापितवान्। अहम् एकं धातुं वदामि। उदाहरणार्थं अस्तु, लट्लकार प्रथमपुरुष एकवचनरूपम् अहं वदामि। इदानीं वन्दते इति अहं वदामि। तस्य उचितं शानच् रूपं निर्माय भवन्तः अत्र पूरयन्तु, वाक्यं पूरयन्तु। अस्तु वा? उदाहरणार्थम् अहम् एकं करोमि। प्रथमं वाक्यम् अस्ति, नारदः ध्रुवकुमारम् उत्थाप्य उक्तवान्। अत्र वन्दते इति अहं वदामि। अत्र नारदः कीदृशः नारदः? वन्दमानः नारदः। अतः अत्र उचितं रूपं भवति क्षम्यताम्, अत्र ध्रुवकुमारम् इत्यस्य अस्तु, द्वयमपि भवितुम् अर्हति। नारदः अपि वन्दते, अपि च ध्रुवकुमारः अपि वन्दते, द्वयमपि भवितुम् अर्हति। अत्र ध्रुवकुमारम् इत्यस्य विशेषणम् अस्ति, अतः नारदः वन्दमानं ध्रुवकुमारम् उत्थाप्य उक्तवान् इति आशयः। एवं वयं कुर्मः। अस्तु, क्रमशः गच्छामः, विपरीतदिशिम् अद्य गच्छामः। परमेश्वरन् महोदय, भवान् आरम्भं करोतु। प्रथमं वाक्यं, अस्तु, द्वितीयं वाक्यम्। अत्र वर्धते इति धातुः। दशरथः डैश् बालान् दृष्ट्वा पृष्टवान् इति। दशरथः किं क्रियापदं? वर्धते। वर्धमानः।
वर्धमानान् दशरथः वर्धमानान् बालान् दृष्ट्वा दृष्टवान्। उत्तमम् उत्तमम्। अस्तु, भवतां प्रश्नाः सन्ति चेत् अर्थः स्पष्टः नास्ति इति चेत् अथवा कोऽपि प्रश्नः अस्ति चेत् कृपया पृच्छन्तु। अस्तु, वयं तृतीयं वाक्यं गच्छामः। जनेव महोदय, भवान् करोतु कृपया। अत्र भाषते इति धातुः। भाषते डैश राजकीयपुरुषेण बहु प्रलपितं भाषमानेन राजकीयपुरुषेण बहु प्रलपितम्। उत्तमं। भाषमानेन राजकीयपुरुषेण बहु प्रलपितम्। उत्तमं। प्रलपितम् इत्यस्य कः अर्थः अत्र? टॉक्ड और सत्यं, राइट, टॉक्ड। इतोपि एकः अर्थः अस्ति, कदाचित् विलपितम् इत्यपि, लैमेंटेड तथापि भवति। अस्तु अस्तु, चतुर्थं वाक्यम् इदानीं शैलजा महोदय, भवती कृपया करोतु। कार्यं अत्र कुरुते। कार्यं कुर्वाणैः सर्वैरपि प्रायः फलं लभ्यते एव। उत्तमं। कार्यं कुर्वाणैः सर्वैरपि प्रायः फलं लभ्यते एव। उत्तमं, धन्यवादः। अग्रे सूर्या महोदय, भवती पञ्चमं वाक्यम्। अत्र धातुः अस्ति कामयते। कामयते, कामयेते, कामयन्ते। सो एते द्विवचने एते अस्ति, मानः उपयुज्यं। कामयमानाय चतुर्थी विभक्ति अस्ति तत्र। तत्र विशेषं कामयमानाय कृपणाय अन्यत् किमपि न रोचते। धनं कामयमानाय कृपणाय अन्यत् किमपि न रोचते। उत्तमम् उत्तमम्। सः अस्तु, तस्मै धनमेव रोचते, अन्यत् किमपि न रोचते इत्यर्थः। अस्तु, मोहिनी महोदय, भवती षष्ठं वाक्यं करोतु। अत्र धातुः अस्ति याचते। याचते, याचेते, याचन्ते. So ete, so ma will come. So it will be yachama. This is pulling over. Yachaman bhikshukaha is pulling. So yachamanaha. So yachamanebhyah bhikshukebhyah prayah sarve kupyanti. उत्तमम्। एतस्य वाक्यस्य कः अर्थः? याचमानेभ्यः भिक्षेभ्यः सर्वे कुप्यते. I mean, whoever are the beggars who are asking, everybody is angry at them. अस्तु, उत्तमम् उत्तमम्। अस्तु, धन्यवादः। राम महोदय, भवान् कृपया सप्तमं वाक्यं करोतु। अत्र वर्तते इति। किंचित वर्तमानात् वृक्षात् फलानि पतितानि इति। क्षम्यतां क्षम्यताम्। आम्, तद् सम्यक् एव, परन्तु अहं मम दोषः, तस्य अन्यः धातुः अस्ति। एकनिमिषम्। अर्थः कः इति चिन्तयन् आस्मि। आम् आम् आम्,
अत्र अनर्थः इति प्रतीयते अत्र धातुः स्पन्दते किञ्चित् स्पन्दमानात् वृक्षात् फलानि पतितानि इति स्पन्दमानः इति तस्य अर्थः कः इति अहं न जानामि महोदय स्पन्दते कोऽपि जानाति वा कम्पते pulsating, vibrating. उत्तमम् उत्तमम् शेकिङ्ग् इति स्थूलतया पल्सेटिङ्ग् वैब्रेटिङ्ग् इदानीं हृदयं स्पन्दते द हार्ट् बीट्स् तथा वैब्रेशन् पल्सेशन् तथा परन्तु अत्र in this context I think it is. in this context कम्पते इति अर्थः अत्र फ्रम् द शेकिङ्ग् ट्री अत्र फार्म् इति लिखितमस्ति परन्तु फ्रम् द शेकिङ्ग् ट्री फलानि पतितानि अस्तु अस्तु किञ्चित् स्पन्दमानात् वृक्षात् इवन् अत्र अपि इति अस्ति अपि मया आच्छादितं हियर् किञ्चित् स्पन्दमानात् अपि वृक्षात् फलानि पतितानि even from a little shaking tree Lightly shaking tree. Yeah. Lightly shaking tree the palani patitan उत्तमं धन्यवादः अस्तु इदानीं नरेश महोदय भवान् अष्टमं वाक्यं करोतु एतस्य अस्ति वर्तते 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 वर्तेते वर्तन्ते so वर्तेते वर्तमान वर्तमान अत्र व्याघ्रेभ्यः अस्ति वर्तमानेभ्यः गृहासु वर्तमानेभ्यः व्याघ्रेभ्यः मृगाः भीताः अस्तु एतस्य कः अर्थः गुहासु गुहासु गुहा षष्टि सप्तमी विभक्ति गुहा बहुवचनं वर्तमानेभ्यः व्याघ्रेभ्यः मृगाः भीताः पंचमी विभक्ति वर्तमानेभ्यः व्याघ्रेभ्यः अन्य मृगाः भीताः सन्ति उत्तमम् अस्तु धन्यवादः गुहा इत्युक्ते केव् वयं सर्वे जानीमः अस्तु धन्यवादः अग्रे शारदा महोदय भवती नवमं वाक्यं करोतु कृपया अत्र आरभते इति आरभते भाषणं डैश् उपन्यासकस्य अभिमुखं सर्वे what is that स्वमुखं सर्वे स्वमुखं सर्वे परिवर्तितवन्तः भाषणम् आरभमाणस्य उपन्यासकस्य अभिमुखं सर्वे स्वमुखं परिवर्तितवन्तः what is that the meaning is given turn परिवर्तितवन्तः what is the meaning of this आरभमाणस्य उपन्यासकस्य अभिमुखं सर्वे स्वमुखं परिवर्तितवन्तः turned what is that I am not able to get everybody turned their faces towards everybody turned their faces towards the speaker towards the starting speaker tata
the Bhashanam starting speaker. Oh, okay. Arpamanasya. Okay. Arpamanasya. Satyam. उपन्यासकस्य अभिमुखम्. Okay, okay. अभिमुखम् इत्युक्ते साक्षात्. Okay, okay. Got it. अस्तु. अस्तु, दशमं वाक्यं कस्य क्रमः? हेमा महोदय, भवती दशमं वाक्यं करोतु. अत्र प्रयतते इति धातुः. ध्वनि मौखिता अस्ति, कृपया अनम्यूट करोतु. प्रयतमानस्य अभि शक्यते. प्रयतमानयोः प्रयतमानेभ्यः. It could be anything. प्रयतमानस्य कार्य. Correct? आम्, सत्यं. प्रयतमानस्य, because we don't have any noun qualifying to which it is qualifying. सत्यं. प्रयतमानस्य कार्यसिद्धिः अवश्यं भवत्येव. प्रयतमानयोः कार्यसिद्धिः अवश्यं भवत्येव. किमपि भवितुमर्हति. Can you explain that, Havar Mahodaya? I didn't understand. Why isn't it Karya Siddhi? Isn't it Visheshanam for Karya Siddhi? न, अत्र अनर्थः किल. It cannot be. Karya siddhihi is प्रयतते इत्यस्य कः अर्थः? To attempt, to try. The one who tries. प्रयत्नं करोति. Efforts will definitely yield result. कार्यसिद्धिः भवत्येव. कार्यसिद्धिः भवति. परन्तु shanach pratyayah can only describe the subject of the sentence. Atra subject karya siddhihi va. Parantu it cannot describe the action that is being done. The shanach is a kartrartaka adjective, visheshanam. Kartrartaka. So it can only describe the doer. Atra karyam itself does not do. Karyam receives the action of doing or trying. But isn't bhavati the verb here? Prayatavanah, right? कार्यसिद्धिः भवति एव. कार्यसिद्धिः भवति. अत्र कार्य in this entire sentence कार्यसिद्धिः is the subject. परन्तु वयं दृष्टवन्तः प्रयतमानः, the trying, we have to look at whether that can be used in the kartrartaka or karmartaka. Atra karyasiddhihi, the karyam is being tried. It is not that thing doing the trying. So in a kartrartaka sense, shanach cannot be used here as a adjective of karyasiddhihi. Suppose there is a word narasya. Narasya. Prayatamanasya narasya. Prayatamaha. That word is qualifying word is not there. That is why I said it could be singular, dual or plural. Satyam. Janasya, narasya, kimapi asti chete the prayatamanasya narasya karyasiddhihi avashyam bhavati eva. अथवा प्रयतमानस्य अनन्तरं कार्यस्य सिद्धिः इति अध्याहारम्. न तथा भवितुं नार्हति. तदेव अहं वदामि. एकनिमिषम्. So this is a very confusing topic, I agree. So this is why I didn't want to introduce karmani shanach. Parantu idanim vayam kurmah. Atra
यथा शैलजा महोदया उक्तवती शैलजा महोदया किम् उक्तवती प्रयतमानस्य कार्यस्य कार्यसिद्धिः इति अस्ति अहं कार्यस्य अस्तु सिद्धिः अस्तु कार्यस्य सिद्धिः किमपि अस्तु वा अत्र अवश्यं भवति अस्तु अवश्यम् इति त्यजामः भवति सुलभं वाक्यम् एतत् वाक्यम् असाधु इति न वदामि परन्तु it does not give the intended meaning. What is the intended meaning? The intended meaning is the tried work is successful. Kimapi एवं किल कार्यं प्रयत्नं न करोति कोऽपि प्रयत्नं करोति कार्यस्य सिद्धिः भवति कार्यं प्रयत्नं न करोति सम्यक् बहु समीचीनम् अस्ति अत्र भाग्या महोदय भवती इदानीम् अवगच्छति वा अत्र कार्यं does not do the prayatamanam. It is not the work that is trying. So if the work is the thing doing the trying, then you can use shanach, because shanach is kartrataka. Parantu the work here is being tried. So actually there is another form, karmani shanach. Adya vayam drakshyamaha. परन्तु तस्य रूपं भवति प्रयत्यमानस्य कार्यस्य सिद्धिः भवति तत् वयं वक्तुं शक्नुमः कौशल नास्ति अत्र पैसिव् कर्मणि तथा वक्तुं शक्नुमः इदानीं पुस्तकम् अस्ति इदानीं किम् अधीते इति चिन्तयामः the learning reading अधीय क्षम्यताम् अधीयमानं पुस्तकम् अस्ति भाग्या महोदय भवती वदतु एतत् सम्यक् वा अधीयमानं पुस्तकम् अस्ति the book that is being read is there तथा तस्मिन् अर्थे सम्यक् वा अधीयमानं पुस्तकं अस्तु इतोपि अधीयमानेन पुस्तकेन भूयते न परन्तु अधीत्यमानं पुस्तकम् अधीयते एव किल अधीयाते वा एकनिमिषम् अधीयानः अधीयानः उत्तमम् एकनिमिषम् अधीते अत्र इ धातोः अधीयाते उत्तमम् अत्र अधीयाते इत्यस्मात् म न आगच्छति मकारस्य अधीयानः अधीयानं पुस्तकम् अस्ति एतत् सम्यक् वा द बुक् दट् इस् बीइंग रेड इस् देयर पुस्तकं नपुंसकलिङ्गम् अस्ति पुस्तकम् अस्ति it sounds right अधीयानं पुस्तकम् अस्तु अहम् इतोपि एकं किं वदामि तस्य वाक्यस्य अर्थः वदतु सा परिचयं कर्तुं एकनिमिषं the book that is being read is there अत्र
अस्तु इतोपि the book that is being किमपि कोऽपि अन्यः धातुः अस्ति वा the book that is being seen इति ईक्षते इति चिन्तयतु the book that is being seen ईक्षमानं पुस्तकम् अस्ति एतत् सम्यक् वा the book that is being seen is there No. Okay, because somebody else is saying. Satyam, the pustakam ikshamanam nasti. The book is not seeing. So, atra the shanach kartrartakaha. Ikshamanam is correct. Ikshamanam pustakam asti iti karmani shanachurukam tat samyak. Because it describes the object. Drishyamanam va ikshyamanam va. Drishyamana dvayamapi samyak. दृश्यते अपि कर्मणि रूपे भवति तत्र दृश् धातुः अत्र भिन्न धातुः ईक्ष् धातुः दृश्यमानं पुस्तकम् अस्ति so if you want to say in active अस्तु अत्र दृश्यति एवं वयं वक्तुं न शक्नुमः किल पश्यत् पुस्तकम् अस्ति इति वक्तुं न शक्नुमः तथा एव ईक्षमानम् इति न ईक्ष्यमानम् अस्ति What we discussed in the earlier classes, yes. But this adhiyamanam, how do you say that? What is the correct form? अहं चिन्तयामि अधीयते इत्यस्य कर्मणि रूपमपि अधीयते एव परन्तु अधीयते अधीयते तत्र यकारः अस्ति अधीयेते इति भवति इति चिन्तयामि न सम्यक् न जानामि दृष्ट्वा परन्तु कर्मणि रूपम् अधीयते तत् जानामि अधीते अधीयते अस्तु उत्तमम् अग्रे गच्छामः कस्य क्रमः न समापितः अनुराधा महोदय आगतवती नमस्कारः भवती 11 वाक्यं कृपया करोतु अत्र धातुः सेवते देवं भक्ते शान्तिः वर्तते भक्ते देवं भक्ते शान्तिः वर्तते सेव इति धातुः सेवते सेवते no what is the meaning I'm trying to understand भक्ते शान्तिः वर्तते to the bhakta the god is giving shanti something like that bhakte in the bhakta shantihi asti oh okay so seva mane correct devam seva mane bhakte shantihi vartate uttama devam seva mane bhakte shantihi vartate अस्तु धन्यवादः अग्रे गच्छामः कस्यापि क्रमः न समाप्तः वा भाग्या महोदय भवती एतद् करोतु 12 वाक्यं छात्रेषु श्रद्धा भवेत् एव ओके अत्र अधीते इति धातुः अधीते what was the meaning of adite read studied studying tata studying okay adhiyaneshu chatreshu shraddha bhavet eva कः अर्थः वाक्यस्य studying right satyam in the studying chatras
The students are studying, right? The studying chatras. In the studying chatras, Shraddha will be there, right? भवेत् एव तस्य कः अर्थः? भवति एव इत्युक्ते इस् देर्, भवेत् एव should be there. Should be there, must be there. Must be. उत्तमम्। अस्तु, पुनः एकं मण्डलं गच्छामः। हेमा महोदय, भवती आरम्भं करोतु। 13 वाक्यम्। What is the verb? Kampate. Itastatah kampamanam rajjum drushtva saha sarpah iti bhrantim praptavan. Kampamanam rajjum. Seeing that rope which was moving, he thought it was a snake. He feared it was a snake. सम्यक् सम्यक्। भ्रान्तिः इत्युक्ते कन्फ्यूषन् किल? It's probably not right, Haivat Mahoday. किमर्थं? Kampamanam, it says Rajjum is Dvitiya Vibhakti, right? So Kampamanam makes sense because Kampamanam is describing Rajjum. Rajju स्त्रीलिङ्ग वा? पश्यामः। Kampamanam. Ukaranta strilinga, like Ukaranta. Denu, like Denu. Denu would be Ukaranta, right? परन्तु अत्र अस्तु स्त्रीलिङ्गे Kampamanam. Okay, Kampamanam. कम्पमानां रज्जुम्। उत्तमम् उत्तमम्। अस्तु, अग्रे गच्छामः। नरेश महोदय, भवान् 14 वाक्यं कृपया करोतु। अत्र भजते इति धातुः। भजते, भजते, भजेते, भजन्ते, भजेते, भजमानः, पौत्रीः, द्वितीय वचन बहुवचनम, भजमानाः, पौत्रीः, दृष्ट्वा पितामही सन्तुष्टा। भजमाना पौत्रीः। भजमानाः पौत्रीः। उत्तमं, बहु सम्यक्। अस्तु, मोहिनी महोदय, भवती अग्रिमं वाक्यं करोतु। अत्र शिरोवेदनया बाधते। What did they say? बाधते। Badhate. So more would be there. Shirovedana is strilinga. So badhate. So badhamanaya shirovedanaya mama bhagini aswastha. कः अर्थः? My sister, what did you say? अर्थः कः? My sister is uncomfortable because or by with painful headache. उत्तमम् उत्तमम्। अस्तु, अग्रिमं शारदा महोदय, भवती करोतु। अत्र भिक्षते इति। भिक्षते, भिक्षमाणेभिः, भिक्षुकाभिः, भिक्षमाणेभिः,
भिक्षमाणाभिः भिक्षुकाभिः सन्तोषः अनुभूतः किम्? भिक्षुकीभिः भिक्षुकीभिः सन्तोषः अनुभूतः किम्? अत्र लिङ्गं किम्? भिक्षुकीभिः इट् इस् स्त्रीलिङ्ग। तर्हि भिक्षमाणाभिः भिक्षुकीभिः सन्तोषः अनुभूतः किम्? उत्तमम् उत्तमम्। अत्र पुल्लिङ्गे कथं भवति? भिक्षमाणैः भिक्षुकैः सत्यं सत्यं भिक्षमाणैः भिक्षुकैः सन्तोषः अनुभूतः किम्? उत्तमम् उत्तमम्। अस्तु अग्रे राम महोदय भवान् करोतु। 17 वाक्यम् अत्र अस्ति आलोचते। आलोचते एते आलोच्यन्ते विशेषेण आलोचमान्यै लेखिकायै प्रशस्तिः प्रदत्ता। प्रदत्ता अर्थः किमिति? प्रस्थितः इत्युक्ते वर्क्। प्रशस्तिः इत्युक्ते her work, is it? No, प्रशस्ति fame, right? Appreciation. Appreciation. अस्तु अस्तु। विशेषेण क्रियापदं किं महोदय? कृपया एकवारं। आलोच्यते। आलोच्यमानै लेखिकायै प्रशस्तिः प्रदत्ता। आलोचमानायै। आलोचमानायै, क्षम्यतां। आलोच्यमाना लोच्यते। अस्तु एषः प्रायः धातुः नास्ति। एषः एव धातुः। लोचते आलोचते। आलोच्यते इत्युक्ते आलोच्यमाना एव सत्यं रूपम्। आलोच्यमानायै लेखिकायै प्रशस्तिः प्रदत्ता। अस्तु अस्तु उत्तमम्। अग्रिमं शैलजा महोदय भवती करोतु। अत्र धातुः अस्ति विक्रीणीते। विक्रीणन्ते भवति। अत्र मा न भवति। विक्रीणाभ्यः शिक्षार्थिनीभ्यः पुस्तकं स्वीकुर्वन्तु। क्रीणानाभ्यः आन आगच्छति खलु मानना क्रीणाना। शैलजा महोदय भवती द्विवचनं वदतु एतस्य। विक्रीणीते क्रीणीते क्रीणन्ते इति बहुवचनं भवति। क्रीणीयाते भवति किल? क्रीणीयाते। अहं नाते इति चिन्तयामि।
क्रीणाते एव महोदय। क्रीणाते एव वा? अस्तु। क्रीणाते क्रीणन्ते। क्रीणाते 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 क्रीणते अस्तु। क्रीणते अस्तु। तर्हि यथा भवती उक्तवती अत्र मकारः नास्ति, आते इत्यनेन समाप्यते, अतः क्रीणा अत्र नाभ्यः वा? क्रीणानाभ्यः क्रीणानाभ्यः शिक्षार्थिनीभ्यः पुस्तकं स्वीकुर्वन्तु। उत्तमम्। अस्तु, अग्रिमम् अत्र सूर्या महोदय भवती करोतु एतत्। उड्डयते इति धातुः। उड्डयते उड्डयेते उड्डयन्ते एते अस्ति। उड्डयमान श्येन्याः स्त्रीलिङ्ग बहुवचनम्। उड्डयमाना पञ्चमी विभक्ति बहुवचनम्। उड्डयमानायाः श्येन्याः शुकशावकः अन्यन्तं भीतः। अत्यन्तं भीतः। अत्यन्तं भीतः। भीतः अस्ति चेत् कुत्रापि पञ्चमी विभक्तिः भवेत् किल। फियर् फ्रम् सम्थिङ्ग्। श्येन्याः इत्युक्ते किं महोदय? ईगल् हाक् तथा ईगल्। शुकशावकः parrots, little parrots, I think. Little parrots. Shukashavakah, the young ones of a parrot. Atyantam bitaha. So the shavakas are afraid of the sheni va atra kim asti? Shena nasti sheni eva kila atra female hawk iti chintayami. White cow. Female hawk. Shiani. एतद् स्त्रीलिङ्गे। तर्हि का विभक्तिः अत्र? पञ्चमी बहुवचनं। पञ्चमी एकवचनम्। एकवचनं। ओ पञ्चमी एकवचनं। श्येन्याः उड्डयमानाः मान्याः श्येन्याः शुकशावकः अत्यन्तं भीतः। परन्तु अत्र आकारान्त स्त्रीलिङ्गशब्दः एव किल। उड्डयमानाः। उत्तमम्। उड्डयमानायाः उड्डयमानायाः श्येन्याः शुकशावकः अत्यन्तं भीतः। अस्तु। परमेश्वरन् महोदय भवान् एतद् करोतु। अग्रिमं 20तमं वाक्यम्। अत्र स्पर्धते इति। स्पर्धते स्पर्धते स्पर्धन्ते स्पर्धमानाभ्यः स्पर्धमानाभ्यः शिष्यार्थिनीभ्यः प्रशस्ति दीयताम्। तत्र प्रशस्तिः अवार्ड् तथापि भवितुम् अर्हति किल। रेकग्निशन् वा? अस्तु। प्रशंसा means appreciated. प्रशंसा praise. अस्तु अस्तु। श्लाघनम् अस्तु। praise recognition. अस्तु, उत्तमं, धन्यवादः। अस्तु, अग्रिमं कः करोति? अनुराधा महोदय भवती करोति वा? अत्र 21तमम्
रावणम् एव आशङ्कते आशङ्कते रावणम् एव सीतायाः मनसि हनुमतः दर्शनात् भीतिः उत्पन्ना सीतायाः मनसि हनुमतः दर्शनात् भीतिः उत्पन्ना sorry what is क्रियापदं किम् आशङ्कते आशङ्कते आशङ्केते I think so सत्यम् आशङ्केते so शङ्क मा नाः आशङ्क आशङ्कमानायाः आशङ्कमानायाः रावणमेव आशङ्कमानायाः सीतायाः मनसि हनुमतः दर्शनात् भीतिः उत्पन्ना एतस्य वाक्यस्य कः अर्थः only looking at Ravana Sita was doubtful Sita in her mind Hanumatah darshanat bhitihi utpanna looking at Hanuman she got afraid fear happened अत्र आशङ्का इत्युक्ते आम् आम् आशङ्का डौट् शङ्कते इति डौट् रावणं नित्यं सततं शङ्कता एवं वा सर्वदा like always doubting about him so she was afraid of Hanuman also अस्तु अस्तु उत्तमम् अस्तु धन्यवादः जनेव महोदय भवान् अग्रिमं करोति वा युवतीनां बान्धवाः तत्र आगताः वेपते इति धातुः वेपते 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 इत्युक्ते कम्पते ओके वेपमानां युवतीनां बान्धवाः तत्र आगताः किञ्चित् वेपमानानां वेपमाना इति शानचरूपं तस्मात् षष्ठी बहुवचने नाम इति प्रत्ययः वेपमानानां युवतीनां बान्धवाः तत्र आगताः तस्य कः अर्थः those who are trembling वेपमानानां युवतीनां बान्धवाः the relatives of the shaking trembling yuvatis ladies came there tatra shaking means maybe some terror incident happened or something trembling with fear astu शारदा महोदय भवती अग्रिमं करोतु वृद्धायां नूतनः अभिलाषः उत्पन्नः वृद्धायां खिद्यते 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 खिद्यमानायां वृद्धायां नूतनः अभिलाषः उत्पन्नः एतस्य कः अर्थः खिद्यते इत्यस्य कः अर्थः सैड् खिद्यते खेदं खेदः उत्तमम् खेदः नूतनः अभिलाषः उत्पन्नः तस्य कः अर्थः some new idea came into their mind Vilashah utpannah desire Vilashah अस्तु उत्तमं धन्यवादः अत्र इतोपि वाक्यत्रयमस्ति राम महोदय भवान् करोतु अत्र पुनः स्पर्धते इत्येव धातुः धातुः कः महोदय स्पर्धते द competing स्पर्ध अहं न श्रुतं स्पर्धते आम् सत्यं
स्पर्धमानासु बालिकासु शालिनी किमपि न श्रूयते। अस्तु, प्रायः किमपि अभवत्। शालिनी तीक्ष्णमतिः। अत्र among the sorry सत्यं सत्यम् among the competing balikas. Shalini is sharp minded. अस्तु, उत्तमम्। निर्धारणसप्तमी इति उच्यते, identifying one among many, तस्मिन् अर्थे। क्षम्यताम्, इंटरनेट् किञ्चित् चिन्ता नास्ति। अस्तु, अग्रिमं कः? मोहिनी महोदय, भवती एतद् करोतु। आतपे मित्रेभ्यः पानकं रोचते। मित्रेभ्यः चतुर्थी विभक्ति here. So what is the प्रतीक्षते? प्रतीक्षते, so प्रतीक्षमानः, so प्रतीक्षमानेभ्यः। आतपे प्रतीक्षमानेभ्यः मित्रेभ्यः पानकं रोचते। सत्यम्, अवगतं वा वाक्यं? They like panakam, the friends. I don't know what pratikshanebhyah mean. Waiting in the प्रतीक्षां करोतु इति wait इति अर्थः। The friends waiting under hot sun, waiting under the hot sun need panakam. They like panakam because they it's like panakam, cooling them down. आम् सत्यं। अस्तु, अन्तिमं सुलभमेव। भाग्या महोदय, भवती एतद् करोतु। लम्बते इति धातुरूपम्। say that again. लम्बते। लम्बते। okay. लम्बमानानि फलानि स्वीकरोतु। उत्तमं। कः अर्थः? लम्बमानानि is like reachable, hanging, low lying, low lying, okay, low hanging falani swikarotu, take the low lying fruits. अत्र का विभक्तिः? लम्बमानानि फलानि द्वितीया विभक्ति। द्वितीया विभक्तिः, उत्तमम्। अस्तु, एतेन एषः अभ्यासः समाप्तः। अत्र किञ्चित् वदामि, किञ्चित् नूतनविषयम्, अपि च एतस्मिन्नेव एकः विषयः अस्ति, तत् वदामि। अत्र कुत्रापि भवन्तः प्रायः जानीयुः, अत्र कुरुते इति अस्ति किल? कुरुते, कुर्वाते, कुर्वते इति रूपम्। अत्र शानच् रूपं कृ धातोः आत्मनेपदी शानच्, आत्मनेपदे क्षानच् रूपम् अस्ति। कुर्वाणः, कुर्वाण, कुर्वाणः, कुर्वाणः, कुर्वाणम् इति। परन्तु अन्यत्र वयं दृष्टवन्तः लेपमान, वेपमान, वन्दमान इति। अत्र नकारः अस्ति, परन्तु अत्र नकारः अस्ति। एतद् प्रायः भवन्तः जानीयुः, नत्वम् इत्युच्यते। इदानीं नत्वस्य बहवः नियमाः सन्ति, कुत्र नकारः नकारः, परन्तु किम् आधारीभूतः एकः नियमः अस्ति। तं नियमम् इदानीं वयं पश्यामः। अत्र सूत्रपाठे गच्छामश्चेत् स्पष्टं भवति।
अत्र एव इति नास्ति सर्वत्र इदानीं रामेण परन्तु अथवा हरिणा परन्तु देवेन न तु देवेन कुत्र एतद् नकारः नकारः इत्युक्ते अत्र एषः एतदेव सूत्रम् अट्कुप्वान्नुं व्यवायति रसाभ्यां नोनः समानवति अत्र अट् कूपु एतदेव एतत् सर्वम् इदानीं त्यजामः एतदेव इदानीं पश्यामः अट् कूपु स्मरणार्थं सुलभं भवति तस्मादेव अहम् एतद् वदामि अट् कूपु अत्र प्रत्याहाराः सन्ति अट् इति प्रत्याहारः अस्ति अट् इत्युक्ते किं माहेश्वरसूत्रेषु किम् अस्तु सर्वे स्वराः ऐ वोण्ट् रिलिक् एवोङ् ऐ औच् अपि च ह य भ र एते सर्वे अत्र रसाभ्याम् इत्युक्ते रसाभ्यां योगे र श अपि च अत्र इतोपि एकमस्ति किल रसाभ्याम् इति अस्ति एतत् सर्वं कथं पठामः इति सर्वम् अन्यः विषयः परन्तु अत्र सुलभरीत्या किञ्चित् स्मरणे भवतु इत्येव मम अभिप्रायः अत्र र श ऋ ऋ अथवा ऋ द्वयमपि भवति यत्र कुत्रापि वाक्ये र अथवा शकारः अथवा ऋ ऋकारः अस्ति इदानीं वाक्ये नास्ति शब्दे कुत्रापि रकारः अस्ति तस्मात् समानपदे किं समानपदे सम्यक् समानपदे इत्युक्ते एकस्मिन्नेव पदे प्रातिपदिकम् अत्र नास्ति रामेण इति प्रातिपदिकं नास्ति एनी वर्ड एनी पदं सुप्तिङन्तं पदं सुबन्तं वा तिङन्तं वा तत्र if you have ra sha r r and following it are following it is a na then this na turns into a na if the intervening letters are any of this at kupu at ityukte any swara followed by ha ya va ra astu ra ityukte nakarah bhaveteva so we can leave out this ra any swara plus ha ya va it can be that athava kupu ku ityukte kavargah ka ka ga gha na ku ityukte pavargah क्षम्यतां कुत्रापि ध्वनिः आगच्छति अत्र पश्यन्तु एकम् उदाहरणं दर्शयामि रूप्य का अत्र षष्टि रूप्यकम् इति चिन्तयतु रुपी एतस्य षष्टि बहुवचनरूपं किम् रूपकाणां रूप्य का नाम वा नाम अस्तु इदानीं पश्यामः अत्र न वा इति पश्यामः रु इति अस्ति रकारः अस्ति रेपः अस्ति तस्मात् उ इप् इ अ क आ सर्वम् अत्र एव एतैः गृहीताः भवन्ति everything is covered by this at kupu so the na becomes na nam evam रूप्यकाणाम् इति रूपं न तु नाम स्पष्टं वा
So all the letters have to be from that group. All the letters have to be from this group. If you look at books that use non-sutra to explain this, they will go into great detail. They will say some step 1, step 2, step 3. Parantu yeshaha eva niyamaha. This is the after some time, I think our ears will tell us. Yeah. I mean, when we hear it, we know. Our ears will tell us after some time. Amam. That satyameva. अस्तु अत्र प्रश्नाः सन्ति वा सुलभनियमः एव तथापि अत्र बहवः किम् अपवादाः सन्ति वस्तुतः 8.4 this chapter itself among the first 30 rules deal with just natvam itopi santi idanim there are many exceptions and counter exceptions to this. Parantu base rule is this. Etat paryaptam idanim asmabhih. So Rupyakani, right? The Bahuvachana. Rupyakani. Natvam. Astu. Prashnaः सन्ति वा अत्र? नो चेत् अग्रे गच्छामः वयम्. अग्रे महोदय अपवादाः काः इति वक्तुं शक्नोति वा? अस्तु प्रसिद्धाः अपवादाः कांश्चन अस्ति चेत् वदतु. रामायणं कथं लिख्यते? रामायणम् अत्र रामायणम् इति एवं लिख्यते. रामायणम् एतत् पाल्यते एव नियमं पाल्यते एव. राम अत्र मकारः पवर्गे अस्ति, र अस्ति, यकारः अस्ति, अतः नकारः. एतत् रामस्य अयनम् इत्यस्य रूपम्. एकस्मिन् पदे रामायणम् इति. अत्र नकारस्य नत्वम्. अस्तु एषः अपवादः नास्ति, उदाहरणमेव. अपवादः प्रायः शूर्पणखा इति वयं जानीमः किल. अत्र नखाः यस्याः शूर्पः इव अस्ति. Like the nakas are like the shurpa, the winnowing basket. Shurpa naka. Atra naka iti bhavet. If you strictly follow this rule, repaha tasmate pakaraha tat pavarge asti akaraha swaraha na nakaraha eva bhavet. Parantu atra naka eva bhavati. Etadrishaha bahavaha apavadaha santi. Like kurvante, why is it not kurvante? Like kurvante. There is ra and kurvante. Kim kurvante? Like there is why is the nan is there? Atra nakarah eva nasti. Kurvate iti bahuvachana rupam. Kurvanti, sorry, kurvanti. Kurvanti is not there. Kurvanti is there, right? Atra vakarah asti kila madhye repah asti. Oh, vakarah atra. अस्तु जोन्तः आमामाम् अस्तु अत्रापि अपवादः तिङन्तपदेषु बहुवचने कदापि नत्वं न भवति एव. प्रथमपुरुष बहुवचन प्रत्ययः इति अस्ति किल, सदा तत्र. That's why I was asking why is it not applicable? Like because if rule is there, ka and ra are there, then na should be na. अस्तु यथा शैलजा महोदय उक्तवती अत्र प्रायः वयं नकारम् अत्र न पश्यामः. There are some rules like अस्तु इतोपि नियमाः सन्ति. I think like Shailaja Mahodaya said, it does not apply to the Bahuvachana Rupam at all. Because it's hard to say T, right, for anything. So I think it's always going to be because it's combined. Arya Janaha.
I don't know whether it's the correct word. Arya Janaha. Jana na bhavati, right? Na bhavati. So the atra again there is a the samana pade. Samana pade ityukte यद्यपि समासे कृते एकं पदं लभ्यते तथापि समानपदे इति प्रवर्तते वा इति न जानामि. I don't know if you join that is why actually Ramayanam is an exception. एकनिमिषं वदामि. Exception? So normally when you join two words like this using a samasa, the natvam usually does not apply in this case. Atra ayanam asti. Atra rakarah nasti. Ramasya eva ayanam. Yadyapi samase krite ekah shabdah utpannah bhavati. Tathapi samana pade it does not fall under samana pade. So the Ramayanam is actually a combination of two words. Ityeva chintayamaha. Tathapi atra natvam bhavati. That is actually an exception. Parantu atra arya kimartam tankaitam na shakna. Samita kimapi abhavat. Parantu arya janaha ityukte aryaha janaha. Tatra you combine two words. The repa is in the first word arya. Parantu nakara is in the second word. So usually it will not take the natvam in that case. तदनन्तरं जकार अज अपि मध्ये अस्ति. It's not in attu. जनः अस्तु जकारः एतदपि अस्ति. जकारः बाधते नियमं बाधते. उत्तरायणम् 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 Ayanam there also. उत्तरायणम् that too is नकारः वा अत्र नकारः उत्तरायणम् एव इति अहं चिन्तयामि. अस्तु पश्यामः. दक्षिणायनं नकारः उत्तरायणं रामायणम् इव अस्तु रामायणमिव प्रायः एषः अपि अपवादः एव इति चिन्तयामि. अत्र यदि भवन्तः द्रष्टुम् इच्छन्ति भाषाकौशलम् अहं पूर्वम् एतद् एकवारम् उक्तवान्. भाषाकौशलं बै अशोक्. निर्व्यापनम् अस्तु तत्र नकारः नास्ति. अस्तु अत्र सः एतस्मिन् विषये वदति. अत्र चन्द्रमुखी शूर्पणखा एवं नत्वस्य विषये सः इतोपि वदति. अतः भवन्तः इतोपि ज्ञातुम् इच्छन्ति चेत् अत्र गत्वा पश्यन्तु. अत्र अहम् आधारीभूतं नियममेव दर्शितवान्. दिस् जस्ट् द बेस् रूल्. all of these rules, following rules, atra bhavantah drashtum shaknuvanti. All of these deal with nakara. Many exceptions and counter exceptions. Astu. Idanim ayam kim kurmah kinchite कर्मणि शानच् विषये पश्यामः. कर्मणि शानच् विषये पूर्वमेव दृष्टवन्तः वयम्. अत्र वाक्यद्वयम् आङ्ग्लभाषायां वदामि. किं अस्तु अत्र I see the God
praying man. Ityukte I see the man who is praying to God. Iti Angla bhashayam. I see the man who is praying to God. Ekam vakyam. I see the God being prayed to by the man. I see the God being prayed to by the man. I see the man was praying to God. Who is praying? Actually, vastutah atra dvayamapi aham vartamane eva vaktum ichchami. Vartamane eva mama vivaksha asti. But in English, you cannot say vartamana without using the past participle form. Being prayed api vartamana arthaha eva. Tasmin arte aham vaktum ishtavan. Astu. Idanim vakyadvayam कथं संस्कृतेन वदामः इति प्रश्नः. कोऽपि प्रथमस्य वाक्यस्य अनुवादं करोति वा? देवं वन्दमानं मनुष्यं पश्यामि. देवं वन्दमानं मनुष्यम् अहं पश्यामि. एकनिमिषं. क्षम्यताम्, अत्र किमपि अभवत्. मम उट्टङ्कने क्लेशः उत्पन्नः. अहं देवं वन्दमानं मनुष्यम् अहं पश्यामि. भक्तम् इति चिन्तयामः. नरम्. I see the devotee. भक्तं पश्यामि. अस्तु, इदानीं शत्रु प्रत्ययान्तम् एकं धातुम् उपयुज्य कृपया वदतु. नम् इति स्वीकरोतु. अहं देवं नमन्तं भक्तं पश्यामि. अहं देवं नमन्तं भक्तं पश्यामि. अत्र पश्यन्तु, अत्र शानच् रूपम्, अत्र शत्रु. परन्तु द्वौ अपि कर्तृर्थकौ. They are describing the doer of the action. Atra bhaktah eva namati. Bhaktah eva vandate. Saha tadrishah bhaktah. Tadrisham bhaktam aham pashyami. Iti artha atra. Vandamanam bhaktam pashyami. Namantam bhaktam pashyami. Atra prashnaha santi va. First you have to understand this. Atra prashnaha santi va. अस्तु, प्रश्नाः न सन्ति चेत् अग्रिमं वाक्यं प्रति गच्छामः. अत्र I see the God being prayed to by the man. अहं man न पश्यामि, अहं God एव पश्यामि. I see the God being prayed to by the man. एतस्य कः अनुवादः? भक्तेन वन्द्यमानं देवम् अहं वन्द्यमानं देवम् अहं पश्यामि. अस्तु, नम् इति धातुम् उपयुज्य कथं भवति? नमन्तं. एकनिमिषम्. इदानीं नम्यमानं. नम्यते नम्यन्ते. पैसिव वॉइस. नमते नम्यते. अस्तु. भक्तः नमति, भक्तेन नम्यते. नम्यमानं अहं पश्यामि. अत्र पश्यन्तु, एतदेव कर्मणि शानच्. प्रश्नः आसीत् वा?
Namyantam or namyamanam? Shatru. तदेव वदामि अस्तु अत्र भक्तः देवं नमति इति अथवा देवं वन्दते इति कर्तरि प्रयोगे वाक्यमस्ति अत्र भक्तेन देवः कर्मणि प्रयोगे कथं भवति नम्यते देवः नम्यते अथवा वन्द्यते अत्र वन्दी इति वस्तुतः वन्दी इति क्षम्यतां वन्दी इति नास्ति नम्य अत्र वन्द्य यक् इति प्रत्ययः अस्ति किल अतः नम्यते वन्द्यते वस्तुतः the passive forms take a conjugation very similar to the atmanepada. They are in atmanepada. Atmanepada sanya asti. As I said, at language level, if you look at it, this is a medio-passive voice. It describes both middle voice and also passive voice. परन्तु किंचित रूपभेदः किंचित रूपभेदः अस्ति instead of vandate you say vandyate but the conjugations are in atmanepada eva namati namyate iti vandate vandyate so do not confuse vandate with vandyate they are different prayogas atra kartari prayogah atra karmani prayogah. So for any dhatu that is conjugated in atmane padam, tasya shanacheva samanvitam kridanta rupam. So the corresponding kridanta rupam for any atmane padam is shanach pratyaya, natu shatri pratyaya. So for vandate, it is vandamana. For vandyate, it is vandyamana. You just have to treat this vandya like another verb and add the mana, ana, kimapi. Atra chintayami sarvada ma agachati eva because vandya will take regular conjugation. Vandyate, vandyate, vandyante. Kriyate, kriyete, kriyante. This is in kri dhatoh karmani rupani. Atah tasya shanach rupam kim bhavati? Kriyaman. Kriyamana. Kriyamanam karyam. Itukte the work that is being done. Atra pashyanti chete, the vandyamanam namyamanam is a karmartaka. It karmartaka. It describes the object. It is a visheshana of the object. Natu kartuhu visheshanam. Karmanaha visheshanam. Etade lakshayantu. It is an adjective of the object. Atra bhaktaha eva vandate. The deva receives the vandanam. Receives the namanam or vandanam. Atrapi. So the deva is the object in this phrase. So it is an object describing kridanta rupam. Idanim itopi see the man drinking the tea. Ata jalam iti chintayama, drinking the water. Etad katam, who is drinking the water? Iti chintayata. Etad katam vadamaha.
जलं पिबन्तं नरम् अहं पश्यामि अहं पश्यामि पिबन्तं नरम् अहं पश्यामि अत्र I see the water, the man, water being drunk by the man. Etadi katham? पेयमानं जलं नरेण पेयमानं जलम् अहं पश्यामि पीयमानम् और पेयमानम् नरेण पीयमानं जलं पीयमानं जलम् अहं पश्यामि अत्र पश्यन्तु the पीयमानं describes the jalam. It is a karmarthaka kridanta pratyaya. Atra kartrarthaka kridanta pratyaya. Pibantam shatra. And shatra and shanach are both kartrarthaka. Parantu karmani shanach. Etasya nama karmani shanach. Karmani shanach describes the karma. Atra prashnaha santi va karmani shanach. Vastutah एषः अस्माकं पाठ्यक्रमे नास्ति तथापि अत्र this is a very commonly used in spoken Sanskritam also. Shabdah shruyamanah asti. Sound is being heard. Tata. Dvanihi shruyamanah asti. Tata. Astu. Atra prashnaha santi va? Astu. Na santi chete अस्तु इतोपि एकः विषयः अस्ति भविष्यत् काले क्षत्रि शानच् कर्मणि शानच् तत् किञ्चित् वदामि अग्रिमकक्षायाम् अनुवर्तयामः तस्य पठनम् अत्र कुर्वन् इति यत् अस्ति कुर्वत् इति चिन्तयामः तत् भविष्यत् काले अपि तस्य निर्देशनार्थं करिष्यन् इति करिष्यत् इति अस्ति सन् सत् सत् इति अस् धातोः भविष्यत् इति अस्ति वस्तुतः भविष्यत् कालम् इत्युक्ते शत्रु भविष्यत् शत्रु रूपम् एतत् भविष्यत् शत्रु इत्यस्य रूपं यथा कुर्वत् इति अस्ति करिष्यत् इति भवति किमपि पठत् पठिष्यत् पठिष्यन् श्वः विद्यालयं श्वः छात्रः विद्यालयं गमिष्यन् धावति किमपि while he will go to the school he will run while he will be going to the school तथा अर्थः पठिष्यन् पठिष्यत्येवं रूपाणि भवन्ति तथा कर्मणि शानचि अपि एवं रूपाणि भवन्ति एव the कर्मणि शानच् just like the शत्रु and शानच् शानच् इत्यस्मिन् अपि वन्दिष्यमान तथा रूपम् अस्ति वन्दिष्यमान इत्युक्ते the devotee who will be praying वन्दिष्यमानः भक्तः श्वः देवालये
bhavati. The praying devotee, the devotee, the will be praying devotee bhavishyati. Bhavishyati. Devalaya bhavishyati. Tata. The devotee will pray in the temple tomorrow. Tata. Karmani shanach api rupani bhavanti. Yata atra kriyate kriyamanaha iti yata asti. Kriyamanam karyam iti yata asti. Tasya karishymanam karyam. प्रायः भवन्तः श्रुतवन्तः स्युः यदा वयं संकल्पं कुर्मः कदापि तत्र करिष्यमाणस्य कर्मणः एवं निर्विघ्नेन समाप्त्यर्थं किमपि विघ्नेश्वर पूजां करोमि किमपि तथा एतद् प्रायः भवन्तः श्रुतवन्तः स्युः करिष्यमाणस्य कर्मणः अत्र पश्यन्तु the work that I will be doing of that work निर्विघ्नेन समाप्त्यर्थं पूजां करोमि विघ्नेश्वर पूजां करोमि किमपि अत्र करिष्यमाणस्य इति भविष्यत् कर्मणि शानच् इत्यस्य प्रयोगः भविष्यत् भविष्यत् कर्मणि शानच् इत्यस्य प्रयोगः अस्तु स्थूलतया अवगतः वा अत्र एवं एतावत् पर्यन्तं प्रश्नाः सन्ति वा I know this is many forms, parantu the concept is evam. Shatra is for parasmai. Shanach and karmani shanach are for atmane. Karmani shanach describes the object. Kartari shanach kartuhu visheshanam asti. Tata bhavishyat kale api shatra shanach dvayoho rupani bhavanti. भविष्यत् शत्रु इत्यस्य रूप सिद्धौ करिष्यत् तथा रूपं शानच् इत्यस्य रूपं भविष्यति वन्दिष्यमानः तथा तथा भविष्यत् कर्मणि शानच् अपि अस्ति क्रियमाणम् इत्यस्य करिष्यमाणं तथा रूपाणि भवन्ति. They are used in the same sense. This will describe an object. Karyam is being done by someone. That being done karyam iti will be done karyam. Tatartha. Astu adya vayam etena samapayamah. Prashna santi chet idanim pritchantu. Mangalashlokam uktva viramama. अस्तु अहं मङ्गलश्लोकं वदामि तदनन्तरं प्रश्नाः सन्ति चेत् पृच्छन्तु कृपया. ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते. ओम शान्ति शान्ति शान्तिः. हरिः ओम श्री गुरुभ्यो नमः. हरिः ओम. अस्तु धन्यवादः. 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 धन्यवादाः. अस्तु. I have one question. This nya in homework, Grihapati you had given nya. So that is nyayamanah, va? That nyayete is it? एवम् एकं धातुं दत्तवान् वा न स्मरामि. एकनिमिषं. कः धातुः? Nya to know jnanam. न तदपि नास्ति. न्या इति तत्र रूपाणि कानि
लट्लकार आत्मनेपदरूपाणि कानि? अहम् अन्विषामि न I didn't get it when अष्टाध्यायी जानीते जानाते जानन्ते सम्यक् जानानः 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 जानीते जानाते जानते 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 यथा जानाते इत्यस्य जानाते जानानः अत्र मा नास्ति अतः अत्र एते इति नास्ति ओ क्षम्यतां मम स्क्रीन् जानीते जानीते जानाते जानते जानीते जानाते इति द्विवचनरूपं जानते तस्य एते इत्यनेन न समाप्यते अतः मकारः नास्ति परन्तु आन इति अन्ते योज्यते अतः जानान इति रूपम्. Yeah, how do you search that in ashtadhyayi.com? I just search nya dhatu. nya dhatoः अपि अत्र ashtadhyayi.com इति गत्वा nya इति धातुः अस्ति. अत्र बहवः धातवः सन्ति प्रायः उचितः धातुः कः इति द्रष्टव्यः. अतः जानाति इति पश्यन्तु ज्ञा अवबोधने इति अस्ति परन्तु अत्र आत्मनेपदम् अत्र जानीते जानाते जानते That is D dhatu or die dhatu? D is it dhatu? न जानामि D एव आम् मम एव दोषः डी इति धातु डयमानः डयते क्योंकि योगा में भी उड्डयन to fly that उड्डयन. I did not know so I wrote न जानामि. मम गृहपाठे न जानामि इति लिखितं मया. धन्यवादः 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 महोदय. अस्तु महोदय. सुधातोः अपि बहवः रूपाणि सन्ति. सु वा कः धातुः? सु धातुः. ओ एवं वा सूयते प्रसूयते सुधातु सूयते प्रसूयते प्रसूयते to give birth to procreate to give birth. आम् प्रसूयमाना किमपि महिला तथा अस्तु उत्तमम्. अन्यः कोऽपि प्रश्नः अस्ति वा? I missed I lost the connection for nya. Was it jananah? जानानः सत्यम्. धन्यवादः महोदय. धन्यवादः. अस्तु शुभरात्रिः.